ఓం నమః శివాయ. ఓం నమో భగవతే వాసుదేవాయ. అందరికీ నమస్కారం. ఈరోజు మనం శివాష్టకాన్ని పఠిద్దాం. ఆది అంతము లేని ఆనంద స్వరూపుడు శివుడు, సృష్టి విద్వాంసాల నాట్యకారుడు, యోగి రూపంలో జ్ఞాన ప్రదాత, రుద్రతాండంలో భయానక మూర్తి, విషాన్ని మింగి లోకాన్ని కాపాడే కరుణామయుడు నీలకంఠుడు. ఓం నమః శివాయ. प्रभुं प्राणनादं विभुं विश्वनादं जगन्नादनादं सदानन्दभाजं भवद्भव्यभूतेश्वरं भूतनादं शिवं शङ्करं शम्भुमीशानमीडे गलेरुण्डमालं तनौ सर्पजालं महाकालकालं गणेशादिपालम् जटाजूटगङ्गोत्तरङ्गैर्विशालं शिवं शङ्करं शम्भुमीशानमीडे मुदामाकरं मण्डनं मण्डयन्तं महामण्डलं भस्मभूषाधरं तम् अनादिं ह्यपारं महामोहमारं शिवं शङ्करं शम्भुमीशानमीडे वटादो निवासं महाट्टाट्टहासं महापापनाशं सदा सुप्रकाशं गिरीशं गणेशं सुरेशं महेशं शिवं शङ्करं शम्भुमीशानमीडे गिरीन्द्रात्मजा सङ्गृहीतार्धदेहं गिरौ संस्थितं सर्वदा पन्नगेहम् परब्रह्म ब्रह्मादिभिर्वन्द्यमानं शिवं शङ्करं शम्भुमीशानमीडे कपालं त्रिशूलं कराभ्यां ददानं पदाम्बोजनं रायकामं ददानं बलिवर्तयानं सुराणं प्रदानं शिवं शङ्करं शम्भुमीशानमीडे शरच्चन्द्रगात्रं गणानन्दपात्रं त्रिनेत्रं पवित्रं धनेशस्य मित्रम् अपर्णाकळत्रं सदा सच्चरित्रं शिवं शङ्करं शम्भुमीशानमीडे हरं सर्पहारं चिताभूविहारं भवं वेदसारं सदा निर्विकारम् श्मशाने वसन्तं दहन्तं मनोजं शिवं शङ्करं शम्भुमीशानमीडे स्वयं यप्रभाते नरशूलपाणे पठे स्तोत्ररत्नं द्विगप्राप्य रत्नं सुपुत्रं सुधान्यं सुमित्रं कळत्रं विचित्रैः समाराध्य मोक्षं प्रयाति. ॐ नमः शिवाय.